मन्यो सहमेजेति महाधनस्य पुरोध संसृजे संसृष्टं धनमुभयं समाकृष्णं सुभ्यं दत्तां वरुणच्च मन्योः बियं ददानावते शत्रुभक्तराजितास्वपनिलयन्तां धन्वनागा धन्वनाजिञ्जये मा धन्वना तीव्रा समुदो जये मा धनशत्रुवरभामं गुणोति धन्वना सर्वाभद्रबुद्धिजो जये मा विश्वतः परिपान्तु सर्वधशान्ति शान्ति शान्तिः ओं सह शीर्षा पुरुषः सहस्राक्ष सहस्रभात् सबूं विश्वतोर्त्वा अक्षतिष्ठदशाङ्गुलं पुरुषे वेदकं सर्वं यद्भूतमच्च भव्यम् उतामृतस्य शेषानः यदन्येन तिरोहति एतानावस्य महिमा अतो जायागुच्छपुरुषः पादो शिवा भवात्मनः ततो विश्वतक्रामतो शासनानसनेभिः तस्माद् विरळजायिता विराजोदिपुरुषः स जातो अचरिच्छतः पश्चात् भूमिमदोपरः यत्पुरुषेण विषाः देवा यज्ञमतं नतः अबद्धं पुरुषं वसं तं यज्ञं वर्षे प्रोक्षन्न पुरुषं जातमकृताः तेन देवा युजन्ता साज्याय शचे तस्मात् यज्ञात् सर्वतः अचिसामानि सज्जरे छन्दांसि सज्जरे तस्मात् तस्मात् जायता तस्मात् जायन्त एकेचोपयातः गावः जज्ञरे तस्मात् जाता जावयः तत्पुरुषं वदतः कथिताव्यकल्पयन् मुखं किमस्य कौ बाहु का भूरूपादा उच्यते ब्राह्मणो सुखमासीत् बाहुराजन्यकृतः पूर्वदस्य द्वैष्यः पज्जाकं शूद्रो जायिता चन्द्रमा मनसो जातः चक्षुः सूर्यो जायिता मुखारेन्द्रश्चाग्निश्च प्राणाद्वायुरजायिता नाभ्यासीदन्तरिक्षं श्रीविष्णोर्जो समुत्ततः पश्चाद्श्रोत्रात् तदा लोकान् कल्पयन् वेदामेतं पुरुषं महन्तम् आदित्यवन्नं तमसत्परस्तात् त्वमेव विद्वान् अमृते भवति नान्यः पन्था विद्यते नायः प्रजापच्यते गर्भ्यन्तः अजायमानो बहुधा विजायते तस्य धीरात् पर्यानयन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यो आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमोर्चा ब्रह्मये अचं ब्रह्मं जनयन्तः देवाग्रे तद्भुवन् यस्वैवं ब्राह्मणो विज्यात् तस्य देवा संवसे ईचिते लक्ष्मी च पत्नोः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनुष्याणाम् अमं मनुष्याणां सर्वं मनुष्याणाम् ॐ तत्सन्देवरावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये देवे स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः बुद्धं जिगाति भेषजं शरणोऽस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ निरञ्जननामरडीं सुवर्णरज्जां चन्द्राभिरन्मयीं लक्ष्मीं जातवेदमावहां तामावह जातवेदलक्ष्मीमनुभागिनीं यस्यामिरण्यमिन्देङ्गामस्मं पुरुषानहम् अस्मपूर्वामृतमज्जास्तिनाथप्रबोधिनीं श्रियं देवीमुपक्वये श्रीर्मादेवी सुतां कांसोऽस्मितामिरञ्जप्राकारामार्द्रां ज्वलन्तीं तत्त्वां तर्पयन्तीं तां पद्मिनी